नमस्ते। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। भारतीयराष्ट्रस्य मेक् इन् इण्डिया पद्धतिः अत्यन्तं प्रोत्साहकजनकमिति DPI दुबाई राष्ट्रस्य मुख्यनिदेशकः सुल्तान मुहम्मद बिन सुबैद अभिप्रैति स्म। अतः एव भारतराष्ट्रस्य विभवाः आगोल राज्यान्तरव्यापारकेन्द्रे सम्यग्रीत्या स्वीक्रियन्ते इति सः प्रास्थौत्। तमिळ् चलच्चित्रनायकस्य अजित् कुमार महोदयस्य नूतन चलच्चित्रं विडामुयार्ची 100 कोटि क्लब् संख्यायां प्रविशति इति जानाति। भारतीयराष्ट्रात् 84 कोटि रूप्यकाणि सम्पादयत् चलच्चित्रमिदं मलेष्या राष्ट्रात् 8.5 कोटि रूप्यकाणि च अलभत। धन्यवादः।